हरिः ॐ श्रीगुरुभ्यो नमः ॐ नमो भगवते वासुदेवाय श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं षष्ठं दशकं विराट्देहस्य जगदात्मत्ववर्णनम् र्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोर्ध्वदेशमपि ते वरसातलन्ते उल्फ खलु महातलमद्भुदात्मन् जङ्खे च जानो किञ्चोरुभागयुगलौ वितलातले द्वे क्षोणीतलं चखनमम्बरमङ्गनाभिः भक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु हालं चिरस्तव समस्तमयस्य सत्यम् एवं जगन्मय तनो जगता श्रितैरप्यन्यैर्निबद्धव पुषे भगवन् नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशवखनास्तव केशवाशाः उल्लासि चिल्लियुगलं द्रुगिणस्य देहम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेषविश्वरचना च कटाक्ष मोक्षः कर्णौ दिशोऽस्वि तव नासिके द्वे लोभत्रपे च भगवन्नथरोत्तरोष्टौ तारागणश्च दशना शमनश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरः जिह्वा जलौ वचनमीशकुन्तपङ्क्तिः सिद्धात यस्वरगणामुखरन्ध्रमग्निः देवा धर्मदेवः तव धर्म इकदेव पृष्टन्त्वधर्म इगदेव अव्य हृदयांबुज अंबुजाक्षिमुद्रिवसन सन्ध्येफ प्रजापतिषण चिंत्र श्रोणीस्थल मृदगण पतोर्न खास्ते हस्तुष्ट्र सैंधव मुखा गगनु कालहा

जीयादितौ वपुरनिर्वचनीयमीश ईदृग् ईदृग्जगन्मय वपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाकुः तस्यांतरात्मवपुषे विमलात्मनेते ते वातालयाधिप नमोऽस्तु इति श्रीमन्नारायणीये स्य जगदात्मत्ववर्णनन्नाम षष्ठं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते